प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपमुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूत भवोद्भवम्। एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चैर्नरस्तदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणुपाप भजावहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृतयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ अस्य श्रीविष्णोर्दिव्य सहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकीनन्दनः सृष्टेति शक्तिः उद्भवः क्षोभणो देवनिति परमो मन्त्रः शङ्खभृन्मन्दकीचक्रीतिकीलकं शारङ्गगन्वागदाधरनित्यस्त्रं रथाङ्गपाणिरक्षोभ्यलिति नेत्रं त्रिसामासामकसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्री विश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः। ध्यानं क्षीरोदन्वत्प्रदेशे श्रुतिमणिविरसत्सैकते तेरमौक्तिकानां मालाकृत्तासनस्थस्फटिकमणिभिर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविदितैर्मुक्तबीजूषवृषैः आनन्दीनः पुनीजादरिनलिनगदा शण्ठपाणिर्मुकुन्दः भूपादो यस्य नाभिर्यदसुरणिनश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्योर्मुखमभिदहनो यस्य वास्तेजमद्भिः अन्तस्थं यस्य विश्वं सुरनरक्षकगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं
मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य एव सिंहासनोपरि आसीनमम्बुदश्याममायताक्षालं कृतं चन्द्राणनं चतुर्बाहुं श्रीवत्साङ्कितरक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो लोकविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्मरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो वरप्रभुः विश्वकर्मा वनुस्त्वष्टा स्थविष्टस्थविरोद्धवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रदर्शनः प्रभूतस्त्रिकबुद्धाव पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो धुराधर्षकृतज्ञकृतिनात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजापः अहः संवत्सरोऽद्याळप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः पुरुषां कपिलमेजात्मा सर्वयोगविनिःसृतः वसुर्पशुवनः सत्यस्तमात्मा संवितस्तमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषापतिः रुद्रो बहुशिरा पुत्रर्विश्वजोनिश्रुतिश्रवाः अमृतः शाश्वतस्थाणुर्महारारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्धामिष्ट्रश्चतुर्भुजः भराजुष्टोर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघोदिकज्योतिर्ता विश्वज्योतिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघश्रुतिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमोजमः वेद्यो वैद्यः सदा योगी वीरः माधवो वधूः अतीन्द्रियो महामाजो महोत्साहो महावनः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्विः अनिर्देश्य श्रीमान् मेरात्मा महात्रिधृते महेश्वासो महीभर्ता श्रीनिवासस्ततां गतिः अनिरुद्धस्वरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्गमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युस्तर्वदृक्सिंहः सम्धाता सन्धिमां स्थिरः अजो दुर्वर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमोधाने सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारतीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रवाक् आवर्तनो निवृत्तात्मा सम्प्रतस्तं प्रवर्तनः अहः संवर्तको वह्निरविलोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वधृक् विश्वभुक्वितुः सत्कर्ता सत्कृतस्नातुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टगच्छुतिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाढी वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपश्रीविष्टप्रकाशनः रोजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्दश्चन्द्रांशुर्भास्करद्वितिः अमृतांशोद्भवोभांशुरेश्वरः औषधं विगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः
कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिगुर्युगावर्तोरहितमाजो महाशनः अदृश्योऽव्यक्तरूपश्च सहस्रदिगमन्तरितम् इष्टो विशिष्टशिष्टशिखण्डीनभुषो विषः क्रोधः क्रोधकर्ता विश्वबाहुर्विनीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवांशः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुदादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरः शौरिर्गणेश्वरः अनुकूलश्च तावत्तः पत्नी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मनिर्धशरीरभृत् महर्धिर्धो बुद्धात्मा महात्मो गरुडध्वजः अतुलशरभोधीनः समनित्यो हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षलोरो विभोमार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानहिताजनः उद्भवः शोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानो ध्रुवः हरर्धिः परमस्पष्टतुष्टपुष्टसुभेक्षणः रामो विरामो विरतो मार्गो नेजो रजो रजः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणतः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो मातुलसौख्यः ऋतुः सुदर्शनः कालः परमेठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानः प्रमाणं बीजमव्ययम् अर्थोरर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोभूर् यद्धर्मयूपो महामखः नक्षत्रणेर्नक्षत्री क्षमः क्षारस्यमीहः यज्ञीज्वरहेद्यश्च क्रतुस्सत्रं धृतां गतिः सर्वदर्शी विमुक्तात्मा दर्पज्ञो ज्ञानोत्तमम् सुपरतसुमुखसूक्ष्मसुघोषसुधरसुहृद मनोहरो वितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशोऽप्यापि नीतात्मानैककर्मकृत् वत्सरो वत्सलो वत्सीरत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुरविधाता कृतरक्षणः गभस्तिने सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता रवीन्द्रो भूरिदक्षिणः सोमको अमृतपः सोमे पुरुजित्पुरुषोत्तमः विनयो जयसत्यसिंहो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः मुम्भो निधिरणन्तात्मा महोदधीशयोऽन्तकः अजोपहारितस्वाभाग्यो वितावित्रप्रमोदनः आनन्दोनन्दनोनन्दः सत्यधर्मात्मविक्रमः महर्षिकविदाचार्यः कृतज्ञो निर्नीपतिः त्रिपदस्त्रदशाध्यक्षो महाशुद्धकृतान्तकृत महावराहो गोविन्दशुकेण नकाञ्जली दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वान्दो तत्कृष्णो दृढसङ्गर्षणोच्युतः वरुणो पारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी मनमाली अलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमः सुधन्वाखण्डवरशो दारुणो द्रविणप्रदः दिवस्प्रक्सर्वदृत्यासो वाचस्पतिरजोनिजः त्रिसामासामगस्सावगर्वाणं भेषजं भिषग सन्न्यासदिच्छमश्रान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्तिदस्रष्टां मुदत्वरेशः गोहितो गोविदर्गोक्ता विभाक्षो विषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत्शिवः श्रीवत्सवक्षः श्रीवास श्रीपति श्रीमताम्बरः श्रीतश्रीश श्रीनिवास श्रीनिधि श्रीविभागः श्रीधर श्रीकर श्रेष्ठ श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्चदानन्दो नन्दज्योतिर्गणेश्वरः गीतात्मा भेदात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्न सर्वदक्षक्षुवनीश शाश्वतस्थिरः भूषणो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान् अर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रविरथः प्रद्युम्नो विरविक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः लोकात्मा लोकेशः केशवः केशिवाहरिः कामदेवः कामबालः कामी कान्तकृतागमः अनिर्देश्य गुरुविष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मनिर्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाप्रभो महाकर्मा महातेजा महोरगः महाक्रतुर्महाविद्वा महाविद्यो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरिता पुण्यः पुण्यकीर्तिरनामजः
मनोजवस्तीर्थकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुवना हरिः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनादिदुश्रेष्ठः सन्निवासस्सुजावनः भूता वासो वासुदेवः सर्वासु निलजोनदः दर्पः दर्पगोदुक्तो दुर्धरोऽथावराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एको नैकस्तवः कट्किं यत्तात् पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यं धृता शीलचलच्छलः मानी मानधो मान्यो लोकस्वामी त्रिलोकधृत सुमेधा मेधजोजन्यः सत्यमेधाधराधरः तेजो वृषोऽत्युदिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशिङ्गो विदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरालिहा शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः अर्को वादसनशृङ्गीतिरं तत्सर्वविद्यजी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहतो महागत्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनोनिलः अमृतांशो मृदुः सर्वज्ञः सर्वलोकः सुलभः सुप्रदः सिद्धः चतुर्जिच्छत्रुदानः न्यग्रोदोरुम्बरश्वत्थचानूरन्ध्रशूदनः सहस्राक्षिः सप्तरिक्वः सप्तैधाः सप्तवाहनः अमूर्तिरणभो चिन्त्रो भयगर्भयनाशनः अणुर्बृहत्कृशस्थूलो निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृद्दधिको योगी योगी शस्त्रवकामः आश्रमः श्रवणः क्षामः सुगन्धो वादिवाहनः धनुर्धरो धनुर्वेदो दण्डो धमयिता धमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियानुभोधः प्रियकृत्प्रीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिर्बुधभुक्तिरो रविर्विरोचनः सूर्यः सविता रविरोचनः अनन्तो हुतभुक्तोक्ता सुखदो नैकदोग्रजः अनिर्विण्णस्तदावर्षी लोकाधिष्ठानमद्भुतः सनातनतमः कविरक्तिरः स्वस्ति तस्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डलीचक्री विक्रम मूर्तिदशासनः शब्दादिकशब्दतः शिशिरशर्वरीकरः अक्रूरः लक्षो दक्षिणः क्षविणाम्बरः विद्वत्तमो वीतभजः पुण्यश्रवणकीर्तनः कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्प्रप्रणाशनः वीरः रक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीर्थितवन्योर्भयावहः चतुरश्रो विधीरात्मा विदिशोऽभ्यादिशोऽभ्यः अनादिपूर्वो लक्ष्मीः सुवीरो रुचिराङ्गदः जनबाधर्मादिधीमो धीमपराक्रमः आधारणिलयोधातः सत्प्रजागरः ऊर्ध्वकसत्त्वचाचारः प्राणदः प्रणमः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः ऊर्ध्वस्वस्थविस्तारस्सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुक्त्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादिदेव च आत्मयोनिस्वयं जातो वैखानः सामगाजनः देवकी नन्दनस्रष्टा क्षितीशः पारनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गदण्डा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधा ओम श्री सर्वप्रहरणायुध ओम नमः परमादीगधीशार्गी शङ्खी चक्रीतनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु परमादीगधीशार्गी शङ्खी चक्रीतनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु परमादीगधीशार्गी शङ्खी चक्रीतनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षत्वो नमः इति संकीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यदिदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् आशुभं प्राप्नुयात् किञ्चित् सोपुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य क्षोत्रस्यथावाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान् यस्वोत्थार्य शुचिस्तद्गतवान् सः
सहस्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यमुत्तमम् न भजन् क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् फलरूपगुणान्वितः रोगाद्वमुच्यते रोगाद्वद्वो उच्येत बन्धनात् भजान् उच्येत भीतस्तु उच्येदापन्नावदः दुर्गां यदितरत्यासु पुरुषः पुरुषोत्तमं स्तुवन् नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो भक्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीजान श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्तिः श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति गतपुण्यानां भक्तानां पुरुषोत्तमे यौस्तचन्द्रार्कनक्षत्रार्कं दिशोर्भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वं तेजोबलं धृतिः वासुदेवात्मकाम्याहुः क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य परभूरच्युतः क्रीडकप्यतरो देवा महाभूतानि दातवः जङ्गमं चेदं जगन्नारायणोत्तमं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकं न च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेतीच्छेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमघं देवं जगत्प्रभुमव्ययं भजन्ति च पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवो नम इति अर्जुन उवाच पद्मपत्रविशालाक्षा पद्मनाभसुरोत्तमा भक्तानाम् अनुरक्तानां त्राता भव जनार्दनां श्रीभगवानुवाच यो मां नामसहस्रेण स्तोतुमिच्छति पाण्डव सोऽहम् एकेन श्लोकेन स्तुतजेव न संशय ॐ नमः इति व्यासोवाच वासनात् वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नमः इति श्रीपार्वत्युवाच केनोपादेन लघुना विष्णोर्नामसहस्रकं पठ्यते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो श्री ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम नाम वरानने ओम नमः इति नमो ब्रह्मोवाच नमो स्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुपाग्रे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ओम नमः इति संशय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धर्मधरः तत्र श्रीर्विजयोगोऽद्वा नीतिर्मतिर्ममे श्रीभगवानुवाच अनन्याश्चिन्तयन् सोमां वेदराः पर्यवासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि विजये आर्ताविषण्णा शिथिलाश्चरीताः घोरेषु जप्याभिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु आर्ताविषण्णा शिथिलाश्चरीताः घोरेषु जप्याभिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु आर्ताविषण्णा शिथिलाश्चरीताः घोरेषु जप्याभिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्कृतं तु मया देव परिपूर्णं तदस्तु ते
काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः धनाः सन्तु जीवेम शरदां शतम्। सर्वं सुगुणमस्तु।